मर्धेन्दुकृतशेखरां लोचनत्रयसंयुक्तां पूर्णेन्दुसदृशाननां तप्तकाञ्चनवर्णाभां सुप्रतिष्ठां सुलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषितां मृणालायात् संस्पर्श दशबाहुसमन्वितां हृदि शूलेन निर्भिन्नं निर्यादस्त विभूषिताम् उग्रचण्डा प्रचण्डा च चण्डोग्रा चण्डनायिका चण्डा चण्डवती चैव चण्डरूपातिचण्डिका आभि शक्तिवीरस्था विसतत परिवेष्टितां चिन्तयेद् जगतां धात्रीं धर्मकामार्थमोक्षदाम्।